ॐ सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द इति श्रीमद्भागवतमहापुराणं नान्गावद् स्कन्धम् अथ दशमोऽध्यायः। मैत्रेय उवाच प्रजापतेर्दुहितरं शिशुमारस्य वै ध्रुवः उपयेमे भ्रमिं नाम तत्सुतौ कल्पवत्सरौ इलायामपि भार्यायां वायोः पुत्र्यां महाबलः पुत्रम् उत्कलनामानं योषिद्रत्नमजीजनते उत्तमस्वकृतोद्वाहो मृगयायां बलीयसा हतः पुण्यजनेनाद्रौ तन्मातास्य गतिं गता ध्रुवो भ्रातृवतं श्रुत्वा गोपामर्शशुचार्पितः जैत्रं स्यन्धनमास्ताय गतः पुण्यजनालयम् गत्वोदीचिं दिशं राजा रुद्रानुचरसेवितां ददर्श हिमवद्रोण्यां पुरीं गुह्यकसङ्कुलां दद्मौ शङ्खं बृहद्बाहुः कं दिशश्चानुनादयन् येनोद्विग्नदृशः क्षत्तः उपदेव्योत्तरसन्मृशम् ततो निष्क्रम्य बलिनः उपदेव महाभटाः असहन्तस्तन्निनादम् अभिप्रेतुरुदायुधाः सतानापततो वीर उग्रधन्वा महारथः एकैकं युगपत् सर्वान् अगन्भानैस्त्रिभिस्त्रिभिः ते वै ललाटलग्नैस्तैः इषुभिः सर्व एव हि मत्वा निरस्तमात्मानम् आशंसन् कर्म तस्य तत् तेऽपि चामुं मृषयन्तः पादस्पर्शमिवोरघाः शरैराविध्यन् युगपदे द्विगुणं प्रचिकीर्षवः ततः परिगनिस्त्रिंशैः प्रासशूलपरश्वदैः शक्त्यरिष्टिभिर्पुषुण्डिभिः चित्रवाज्यैः शरैरपि अभ्यवर्षन् प्रकुपिताः सरतं सहसारथिम् इच्छन्तस्तत्प्रतीकर्तुम् अयुतानि त्रयोदश औतानपादिः स तथा शस्त्रवर्षेण भूरिना न उपादृश्यतच्छन्नः आसारेण यथा गिरिः हाहाकारस्तथैवासीत् सिद्धानां दिवि पश्यतां हतोऽयं मानवः सूर्यो मग्नः पुण्यजनार्णवे न धत्सु यातु धानेषु जयकाशिष्वतो मृदे उदतिष्ठद्रतस्तस्य निहारादि इव भास्करः धनुर्विस्फुर्जयन् दिव्यं द्विषतां केदमुद्वहन् अस्त्रौघं यदमद्भानैः गणानीकमिवानिलः तस्य ते चापनिर्मुक्ता भित्त्वा वर्माणि रक्षसां कायानाविविशुस्तिग्मा गिरीनशनयो यथा बल्लैः सञ्चिध्यमानानां शिरोभिश्चारुकुण्डलैः ऊरुभिर्हेमतालाभैः दोर्भिर्वलयवल्गुभिः हारकेयूरमुकुटैः उष्णीषैश्च महाधनैः आस्तृतास्तारणभुवो रेजुर्वीरमनोहराः हतावशिष्टा इतरेरनार्जिराधे रक्षोगणाः क्षत्रियवर्यसायकैः प्रायो विवृक्नावयवा विदुद्रुवुः मृगेन्द्रविक्रीडितयूतपायिव अपश्यमानस्य तथा तथायिनं महामृधे कञ्चन मानवोत्तमः पुरीं दिदृक्षन्नपि नाविशद्विषां न मायिनां वेद चिकीर्षितं जनः
इति ब्रुवंश्चित्ररथस्वसारथिं यत्तः परेषां प्रतियोगशङ्कितः शुश्रावशब्दं जलधेर्यिवेरितं नभस्वतो दिक्षुरजोन्वदृश्यत क्षणेनाच्छादितं व्योम गणानीकेन सर्वतः विस्फुरत्तडिता दिक्षु त्रासयत्स्तनयित्नुनां ववृषोरुधिरौघासृक् पूय विन्मूत्रमेधसः निपेतुर्गगनादस्य कबन्धान्यग्रदो नघ ततः कीदृश्यत गिरिः निपेतुः सर्वतोधिशं गदा परिगनिस्त्रिंश मुसलाः साश्मवर्षिणः अहयोशनि निश्वासा वमन्तो अग्निं मृषाक्षिभिः अभ्यदावन् गजामत्ताः सिंहव्याघ्राश्च यूतशः समुद्रवूर्मिभिर्भीमः प्लावयन् सर्वतो भुवम् आससादमहाह्रादः कल्पान्त इव भीषणः एवं विधान्यनेकानि त्रासनान्यमनस्विनां ससृजुस्तिग्मघतय आसुर्या माययासुराः ध्रुवे प्रयुक्तामसुरैः तामायामतिदुस्तरां निशाम्य तस्य मुनयः क्षमाशंसन् समागताः मुनय ऊचुः औतानपादे भगवान् स्तव शार्गधन्वां देवः क्षिणोत्वावनतार्तिहरो विपक्षान् यन्नामधेयम् अभिधाय निशम्य चाद्धा लोकोञ्जसा तरति दुस्तरमङ्ग मृत्युम् श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे 10मोऽध्यायः।